श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतो वन्दे भगवन्तो पुनः पुनः। इदानीं सिद्धांत सूत्रं भाष्यकारैः व्याख्यातम् आनंदमयो अभ्यासः। एषः यः आनंदमयः वर्तते सः परमात्मा एव मुख्यः आत्मा इत्युक्ते परमात्मा एव भवितुम् अर्हति। कुतः? अभ्यासात् इत्युक्ते अयम् आनंद शब्दः परमात्मनि एव बहु कृत्वा अभ्यस्यते। आनंद शब्दस्य परमात्मनि एव बहुवारं प्रयोगः दृश्यते। कथं? बहूनि एतादृश वाक्यानि आनंद शब्द बोधकानि वाक्यानि भाष्यकारैः अत्र प्रदर्शितानि। अतः एवं रूपेण आनंद शब्दस्य बहु कृत्वा परमात्मनि एव अभ्यासात् अयम् आनंदमयः कः? परमात्मा। अतः अस्माकं पक्षः कः आसीत् कि अन्नमयादि प्रवाहे पतितः एषः अन्ते पठितः यः आनंदमयः सः कः? आनंदमयः कः इत्युक्ते आनंदमयः आत्मा। तत्र आत्मशब्दस्य प्रयोगः वर्तते। एतम् आत्मानम् उपसंक्रम्य आत्मशब्दस्य प्रयोगः। आत्मा द्विविधः, जीवात्मा परमात्मा च। तर्हि एषः आनंदमयः कः आत्मा? किं मुख्यः आत्मा अथवा अमुख्यः आत्मा? अमुख्य आत्मा इत्युक्ते जीवात्मा अथवा मुख्य आत्मा नाम परमात्मा। पूर्वपक्षिणा किम् उक्तं? एषः आनंदमयः जीवः अस्ति, है ना? कतिभिः हेतुभिः पूर्वपक्षिणा जीवः मुख्यः आत्मा, जीवः आनंदमय इति उक्तं हेतुत्रयेण, है ना? प्रियाद्यवयवयोगात् अथवा अन्नमय प्रवाहपतितत्वात्, प्रियादि अवयवयोगात्, शारीरत्वश्रवणात् इति। इदानीं सिद्धान्तः उक्तः एतावता। इदानीं पूर्वपक्षिणा ये त्रयः हेतवः उक्ताः सन्ति तेषां निराकरणं करणीयम्। अतः इदानीं क्रमशः तत् निराक्रियते। कथं? यत् उक्तं प्रथमः कः हेतुः आसीत् पूर्वपक्षिणः? अन्नमयादि प्रवाहपतितत्वात् इति। तदत्र उच्यते यत्तोक्तम् अन्नमयादि अमुख्यात्म प्रवाहपतितत्वात् आनन्दमयस्यापि अमुख्यत्वम् इति। इत्युक्ते अन्नमयः मुख्यः आत्मा नास्ति, प्राणमयः मुख्यः आत्मा नास्ति, मनोमयः अपि मुख्य आत्मा नास्ति, विज्ञानमयः अपि मुख्य आत्मा नास्ति। तर्हि अकस्मात् एषः आनन्दमयः मुख्य आत्मा कथं भवितुमर्हति इति पूर्वपक्षस्य आशयः आसीत्। सः किं वदति कि अन्नमयात् आरभ्य विज्ञानमयपर्यन्तम् एषः यः आत्मा वर्तते सः अमुख्य आत्मा वर्तते, नाम जीवात्मा वर्तते। तर्हि तस्मिन्नेव प्रवाहे पठितः आनन्दमयः अपि जीवात्मा एव स्यात्। सः अकस्मात् परमात्मा कथं भवेत्? यतोहि कश्चित् प्रवाहः वर्तते किल, तदा भाष्यकारः किं वदन्ति? नासो दोषः, नासो दोषः। कारणं दीयते आनन्दमयस्य सर्वान्तरत्वात्। यद्यपि आनन्दमयः एतस्मिन् प्रवाहे पठितः वर्तते, अतः अन्नमयादारभ्य विज्ञानमयपर्यन्तम् आत्मा एषः आत्मा मुख्यः आत्मा न भवितुम् अर्हति। अमुख्य नाम जीवात्मा एव अस्ति। किन्तु एषः आनन्दमयः अस्ति, सः आनन्दमयः सर्वान्ते पठितः वर्तते। अतः सर्वान्तरपठितत्वात् एषः आनन्दमयः परमात्मा भवितुम् अर्हति। कथं सर्वान्ते पठितम् अतः आनन्दमयः मुख्यः आत्मा भवति कथं? तर्हि किञ्चित् अस्माभिः एतद् द्रष्टव्यं वर्तते। एकम् उदाहरणमत्र भाष्यकारः वदन्ति कि यद्यपि शास्त्रं लोकं न अनुसरति, सामान्यतया शास्त्रं लोकं न अनुसरति इत्युक्ते जनाः यत् चिन्तयति तथैव शास्त्रं वदति इति न। इत्युक्ते शास्त्रं लोकानुकूलं न भवति, अपितु लोकाः शास्त्रानुकूलः भवेयुः। इत्युक्ते शास्त्रं लोकेन नियन्त्रितम् अथवा नियमितं न भवति।
लोकाः शास्त्रेण नियमिताः वा नियन्त्रिताः भवेयुः इति सामान्यतया वर्तते, है न? किन्तु शास्त्रमपि यदा जनान् बोधयति, शास्त्रमपि यदा जनान् बोधयति, उपदिशति, तदा शास्त्रमपि लोकबुद्धिम् अनुसरति। लोकबुद्धिम् अनुसरति इत्युक्ते यया बुद्ध्या, यया प्रणाड्या जनाः शास्त्रीयं विषयम् अवगच्छेयुः, तया एव प्रणाल्या शास्त्रम् उपदिशति इति शास्त्रस्य वैशिष्ट्यं वर्तते। अतः तेन किं भवति? तेन एवं भवति कि कदाचित् शास्त्रस्य कश्चित् अत्यन्तं गूढः विषयः भवति। शास्त्रं यदि साक्षात् उपदिशेत् तर्हि लोकानाम् अवगमनमेव न भवेत्, ज्ञानमेव न स्यात्। अतः शास्त्रं किं करोति कि आदौ यया प्रणाल्या जनाः तत् शास्त्रीयं विषयम् अवगच्छेयुः, तया प्रणाल्या शास्त्रं तद् उपदिशति। उदाहरणं पश्यामः कि यदि इदानीं चिन्तयतु, परमात्मा कथमस्ति? परमात्मा तद् असङ्गो हि अयं पुरुषः, सच्चिदानन्दस्वरूपः, कूटस्थः, नित्यः, निर्वयवः परमात्मा वर्तते। इदानीं केवलम् एतादृशमेव शास्त्रेण यदि साक्षात् उपदिश्यते कस्यचित् कृते, तर्हि परमात्मनः स्वरूपं किम् अस्ति जनानां बुद्धौ एव न प्रविशति। अतः शास्त्रं किं करोति? परमात्मनः किञ्चित् रूपं, काल्पनिकं रूपं कृत्वा जनानां कृते बोधयति। सर्वसङ्कल्पः, शान्तरसः, सर्वगन्धः इत्यादि रूपेण तत् बोधयति। हिरण्यश्मश्रुः, हिरण्यकेश एवं रूपेण बोधयति। तेन किं भवति? तेन जनानां, यतोहि जनानां या बुद्धिः भवति, सा बुद्धिः साकारं रूपमेव ग्रहीतुं शक्नोति, निराकारं रूपं ग्रहीतुं न शक्नोति। अतः जनानां बुद्धिः एवं निर्गुणं निराकारं यत्किमपि वस्तु वर्तते तस्य ग्रहणं सहजतया न करोति। यत्र किमपि रूपम् अस्ति, नाम रूप आकार सहितं किमपि वस्तु वर्तते तस्य ग्रहणं सहजतया बुद्धिः करोति। अतः शास्त्रमपि किं करोति? आदौ एतादृशमेव तत्त्वम् उपदिशति। निर्गुण निराकार तत्त्वम् अस्ति तदपि सगुण साकार रूपेण उपदिशति। यदा सगुण साकार रूप तस्मिन् तत्त्वे जनानां बुद्धिः सुदृढा भवति, तत्र निष्ठा भवति, ततः परं निर्गुण निराकार रूपस्य उपदेशं शास्त्रं करोति इति शास्त्रस्य काचित् विशिष्टा शैली वर्तते। अतः सा शैली अत्रापि अनुस्रियते। कथं? तद्भाष्यकारः वदन्ति, मुख्यमेव हि आत्मानम् उपदिदिक्षु शास्त्रं लोकबुद्धिम् अनुसरत्। शास्त्रं किं करोति? लोकबुद्धिम् अनुसरत्, नाम लोकबुद्धेः अनुसरणं कुर्वत्। कीदृशं शास्त्रं? मुख्यम एव हि आत्मानम् उपदिदिक्षु। यः मुख्यः आत्मा वर्तते तस्य मुख्यस्य आत्मनः एव उपदेशं कर्तुम् इच्छुकं यद् शास्त्रं वर्तते तद् शास्त्रं लोकबुद्धेः अनुसरणं कुर्वत् किं करोति? अन्नमयं शरीरम् अनात्मानम् अत्यन्त मूढानाम् आत्मत्वेन। इदम् अन्नमयं यद् शरीरम् अस्ति तद् अन्नमयं शरीरम् एव आत्मा इति अत्यन्तं मूढा, इत्युक्ते प्राकृताः लोकायतिकाः जनाः सन्ति, ते शरीरमेव आत्मा इति मन्यन्ते। तर्हि शास्त्रं किं करोति? तेभ्यः अस्तु शरीरमेव आत्मा, नाम आत्मा अस्ति इति ते अवगच्छेयुः। तर्हि अस्तु, ते किम् अवगच्छन्ति? शास्त्रमेव शरीरमेव आत्मा, अन्नमयम् इदं यद् शरीरम् अस्ति शरीरमेव आत्मा। तर्हि शास्त्रं तेषां कृते शरीरमेव आत्मा इति उपदिशति। यदा तेषां पुनः विवेकः भवति, शरीरम् आत्मा कथं भवितुमर्हति? शरीरे तु वृद्धिः भवति, अपचयवत् शरीरम् अस्ति, तर्हि शरीरं कथम् आत्मा भवितुमर्हति? यदा विवेकः भवति तदा शास्त्रं वदति न, शरीरम् आत्मा नास्ति, प्राणः आत्मा। तर्हि प्राणः अपि विकारी अस्ति, अविकारी तु नास्ति, प्राणः अपि विकारी अस्ति, अपि च प्राणः अपि गमनागमनं करोति, आत्मा तु विभु वर्तते। तर्हि प्राणः कथम् आत्मा? तदानीं शास्त्रं किं करोति? न प्राणः अपि आत्मा नाम तावत् लेवल् मध्ये ते कदा आगच्छति कश्चित् जनः, तदा शास्त्रं किं वदति? अस्तु तर्हि प्राणः अपि आत्मा नास्ति, मनः आत्मा। प्राणापेक्षया मनः किञ्चित् सूक्ष्मम् अस्ति, है ना?
किन्तु मनः अपि यदा सः जनः पुनः विचारयति, मनः आत्मा इति रूपेण यदा सः उपासनां करोति तदानीं पुनः विचारयति मनः अपि आत्मा कथं भवति। मनसि अपि विकारः आगच्छन्ति, काम क्रोध लोभ मोह मात्सर्यादि विकारः मनसि आगच्छन्ति। अनन्तरं सुषुप्ति अवस्थायां मनः न भवति इत्युक्ते तत्समये आत्मा न भवति वा, सुषुप्ति अवस्थायाम् आत्मनः अभावः भवति वा, आत्मा तु त्रिषु कालेषु अपि विद्यते इति आत्मनः स्वरूपमस्ति। तदानीं शास्त्रं पुनः किं करोति, न मनः आत्मा नास्ति, विज्ञानमयः, विज्ञानं नाम बुद्धिः आत्मा वर्तते। एवं रूपेण पूर्वपूर्वस्य निराकरणं कृत्वा कृत्वा अन्ते यद् उपदिश्यते तद् वस्तुतः मुख्यं तत्त्वं भवति, मुख्यः आत्मा भवति। तद् सा प्रणाली अत्रापि अनुसृता वर्तते। अतः अन्नमयं शरीरं, पुनः पठामि, अन्नमयं शरीरम् अनात्मानम्, अन्नमयं शरीरं यदस्ति तत्तु अनात्मा वर्तते। अतः अनात्मानम् अत्यन्तमूढानाम् आत्मत्वेन प्रसिद्धम्, अन्नमयं शरीरम् अत्यन्तमूढानाम् आत्मरूपेण प्रसिद्धम् अस्ति, है न। तत् प्रसिद्धम् अनुद्य नाम यत् प्रसिद्धम् अस्ति तदेव उक्त्वा अस्तु अन्नमयं शरीरमेव आत्मा इति शास्त्रेण अनुद्य उक्त्वा किं क्रियते, मूषा निषिक्त द्रुत ताम्रादि प्रतिमावत् ततः अन्तरम् इत्येवं पूर्वेण समानम् उत्तरम् अनात्मानम् आत्मा इति ग्रहायत्। एतदेकमेव वाक्यमस्ति, ग्रहायत् नाम एवं ग्रहणं कुर्वन् शास्त्रं किं कथं, मूषा निषिक्त द्रुत ताम्रादि प्रतिमावत्। मूषा निषिक्त, मूषा इत्युक्ते तत् डाई, इंग्लिश भाषायाम् उच्यते किल डाई, यथा तांबा या लोहे का जैसे कोई बर्तन या कोई भी ऐसा पात्र बनाना है तो वहाँ वो क्या कर देते हैं, ऐसी डाई बनी होती है, तांबा या पीतल को जो भी गर्म करके उसको पिघला कर डाई में डालेंगे, उसी आकार वाला तांबा उभरा हो जाता। तद्वदेव अस्माकं चित्तमपि यद् अस्माकं ध्येयं वस्तु भवति तदाकारकमेव चित्तं भवति, तदाकारकमेव चित्तम्। अतः शरीरम् आत्मा इति यदा ज्ञानं भवति तदानीं चित्तमपि एतादृशमेव भवति, मनः आत्मा तदानीमपि चित्तं, यः विषयः भवति तदनुगुणमेव अस्माकं चित्तं भवति। अतः एवं आत्मानं ग्रहायत् प्रतिपत्ति सौकर्यापेक्षया, प्रतिपत्ति नाम ज्ञानं, प्रतिपत्ति सौकर्यापेक्षया नाम शास्त्रम् एवं किमर्थं करोति, पुनः प्रश्नः अस्ति कि यदि अन्नमयः आत्मा नास्ति, प्राणमयः आत्मा नास्ति, तर्हि शास्त्रम् अन्नमयः आत्मा इति किमर्थं वदति, न वदेत्। साक्षात् आनन्दमयः आत्मा इत्येव शास्त्रं वदेत् किल, आदौ अन्नमयः आत्मा इति किमर्थं वदति, तदा अत्र उत्तरमस्ति, प्रतिपत्ति सौकर्यापेक्षया प्रतिपत्तिः भवति नाम ज्ञानं भवति, सहजतया ज्ञानं भवति, अन्यथा ज्ञानं न भवति। यथा कश्चित् नर्सरी मध्ये बालकः विद्यालये गच्छति, तस्य कृते साक्षात् भाष्यस्य पारायणं कार्यते, अध्ययनं कार्यते, किमपि बुद्धौ तस्य प्रविशति वा, न प्रविशति, तस्य कृते अ इति वर्णः अस्ति, तर्हि सः पृच्छति अ इत्युक्ते किम्, अस्माभिः एवम् उच्यते अ इत्युक्ते अन्यत् किम्, अ इति एकः वर्णः अस्ति, किन्तु तस्य बुद्धौ किमपि न प्रविशति। अतः आदौ किं क्रियते, अ इति बोधयितुम् अध्यापकः यः भवति सः एप्पल् इति दर्शयति, ए फार् एप्पल्, अनार् दर्शयति, इत्युक्ते इदानीम् अकारस्य अनन्तरम् अनार् दाडिमस्य न कोऽपि सम्बन्धः वर्तते, एप्पल् इत्यस्य न कोऽपि तथा साक्षात् सम्बन्धः अस्ति। अ इति वर्णः भिन्नः वर्तते, एप्पल् इति यद् वस्तु वर्तते तत् सर्वात्मना भिन्नमस्ति। तथापि अस्माभिः कञ्चित् काल्पनिकं सम्बन्धं योजयित्वा बोधनं क्रियते छात्रस्य कृते, तेन सहजतया अस्तु तस्य बुद्धौ एवं प्रविशति। इदानीं भवतः कृते पुनः ए फार् एप्पल् इति इत्यस्य आवश्यकता नास्ति, स्तरः उपरि आगतः, है न। अतः शास्त्रमपि एवमेव, यः जनः यस्य जनस्य यः स्तरः वर्तते तदेव शास्त्रं बोधयति। एतदेव वस्तुतः शास्त्रस्य शास्त्रत्वं, शास्त्रस्य वैशिष्ट्यमस्ति। अतः शास्त्रमपि आदौ अन्नमयः आत्मा, प्राणमय आत्मा, मनोमय आत्मा इति बोधयित्वा सर्वान्ते किं वदति तदुच्यते सर्वान्तरं, सर्वान्तरमस्ति अस्माकम् आनन्दमयः। अतः सर्वान्तरं मुख्यम् आनन्दमयम् आत्मानम् उपदिदेश,
उपदिदेश उपदेशं कृतवत् शास्त्रम् इति श्लिष्टतरं तदेव वस्तुतः अत्यन्तं सर्वोत्कृष्टः मार्गः वर्तते। कथं तर्हि एकः न्यायः वर्तते, सः न्यायः अत्र उच्यते अरुन्धती दर्शनन्यायः, पूर्वमपि उक्तमस्ति तथा कि यथा अरुन्धती निदर्शने अरुन्धती एकं नक्षत्रमस्ति, एका तारा वर्तते, अतः अरुन्धती निदर्शने बह्वीषु अपि तारासु अमुख्यासु बह्व्यः ताराः वर्तन्ते आकाशमण्डले, किन्तु तत्र एका एव अरुन्धती वर्तते। अन्याः ये ताराः सन्ति ताः अरुन्धती न सन्ति, किन्तु तथापि अन्यासां ताराणां कृते इयम् अरुन्धती इति आदौ दर्शयित्वा पुनः तस्याः निराकरणं कृत्वा या मुख्या अरुन्धती वर्तते तस्याः दर्शनं कार्यते। अतः अरुन्धती दर्शनन्यायः अथवा शाखाग्रचन्द्रन्यायः इत्यपि कश्चित् न्यायः वर्तते। सः न्यायः अपि प्रायः समान एव वर्तते शाखाग्रचन्द्रन्यायः। अतः तारासु अमुख्यासु अरुन्धतीषु दर्शितासु या अन्त्या प्रदर्श्यते अंतिम रूपेण या तारा प्रदर्श्यते सा मुख्यैव अरुन्धती भवति, सा एव मुख्या अरुन्धती भवति। एवमेव अत्रापि अन्नमयादि अमुख्यात्मेषु प्रदर्शितेषु यः अन्तिम रूपेण प्रदर्श्यते आनन्दमयः सः एव वस्तुतः मुख्यः आत्मा वर्तते। एवं यहापि आनन्दमयस्य सर्वान्तरत्वात् मुख्यम् आत्मत्वम्, अतः आनन्दमयस्य मुख्यम् आत्मत्वं वर्तते इति प्रथमः यः युक्तिविशेषः वर्तते तस्य उत्तरं दत्तमस्ति। द्वितीयादि इदानीं तदुच्यते यत्तु ब्रूषे किं द्वितीयमस्ति प्रियादि अवयवयोगः, कि एषः यः आनन्दमयः वर्तते तस्य अवयवानां कथनमस्ति। यद्वस्तु सावयवं भवति तद् नित्यं न भवति, अनित्यमेव भवति, तर्हि आनन्दमयः इति मुख्यः आत्मा उच्यते, परमात्मा उच्यते, तर्हि परमात्मा तु नित्यः अस्ति, अत्र तु तस्य अवयवानां कथनमस्ति। तर्हि आनन्दमय मुख्यस्य परमात्मनः अवयवाः कथं भवितुम् अर्हन्ति इति प्रश्नः पूर्वपक्षिणः, तदुत्तरं दीयते। यत्तु ब्रूषे नाम पूर्वपक्षी यत् ब्रूषे प्रियादीनां शिरस्त्वादि कल्पना अनुपपन्ना कस्य मुख्यस्य आत्मनः इति, यः मुख्य आत्मा वर्तते नाम परमात्मा तस्य प्रियमेव शिरः, मोदः दक्षिणः पक्षः, प्रमोदः उत्तरः पक्षः, एवं रूपेण या कल्पना वर्तते सा कल्पना मुख्यस्य आत्मनः न भवितुम् अर्हति, मुख्यस्य आत्मनः अनुपपन्ना इति यद् पूर्वपक्षिणा यदुक्तमस्ति तस्य उत्तरं दीयते। अतीत अंतरोपाधि अतीत अनंतरोपाधि जनिता सा न स्वाभाविकी इति अदोषः। कः अर्थः कि अतीतः यः अन्तरः नाम उपाधि इत्युक्ते तर्हि आनन्दमयस्य अतीतः अन्तरः कः वर्तते, विज्ञानमय वर्तते तर्हि उपाधि नाम विज्ञानमयकोशः, तर्हि विज्ञानमयकोशकृता सावयत्वकल्पना वर्तते इत्युक्ते नाम अवयवानां या कल्पना वर्तते सा कल्पना अन्नमयात् आरभ्य विज्ञानमय पर्यन्तम् अस्ति। अन्नमयात् आरभ्य विज्ञानमय पर्यन्ता या अवयवानां कल्पना वर्तते सा कल्पना अत्रापि अनुवर्तते। यद्यपि आनन्दमयस्य अवयवाः न सन्ति किन्तु तथापि अन्नमयस्य अवयवाः, प्राणमयस्य, मनोमयस्य, विज्ञानमयस्य अवयवाः सन्ति। तर्हि इयं या अथवा अयं यः संस्कारः वर्तते, अवयव संस्कारः वर्तते, सः संस्कारः आनन्दमये अपि अनुवर्तते, सः संस्कारः आनन्दमये अपि अनुवर्तते। अतः यद्यपि अत्र अवयवाः न सन्ति, प्रियादि अवयवाः न सन्ति, एते सर्वेपि अवयवाः विज्ञानमय कोशपर्यन्तः अवयवाः सन्ति। प्रियादि अर्थात् प्रियमेव शिरः तद् आसीत् किल, तत्र तस्य प्रियमेव शिरः, मोदः दक्षिणः पक्षः, प्रमोदः उत्तरः पक्षः, ब्रह्मपुच्छं प्रतिष्ठा एवं रूपेण। अतः प्रियादि, प्रिय, मोद, प्रमोद एवं रूपेण एते अवयवाः सन्ति आनन्दमयस्य। तु वस्तुतः एते अवयवाः सन्ति एतेषां सन्ति। अतः आनन्दमयात् पूर्वं यः कोशः पठितः वर्तते विज्ञानमय,
तस्य एते अवयवाः सन्ति, किन्तु एतेषाम् अवयवानां यः संस्कारः वर्तते, संस्कारः अत्रापि अनुवर्तते। कथम्? एतदर्थम् एकः न्यायः वर्तते, कदाचित् मया पूर्वम् उक्तः स्यात्, लशुनभाण्डन्यायः इति। सिद्धान्तलेशसङ्ग्रहे इति एकः ग्रन्थः अस्ति अद्वैतस्य, तत्र एषः न्यायः आगच्छति। लशुनभाण्डन्याय इत्युक्ते किम् अस्ति, तस्य दार्ष्टान्ते कथं समन्वयः भवति कि यद्यपि कश्चित् सन्यासी भवति, कश्चित् सन्यासी भवति, यथार्थ सन्यासी अस्ति, किन्तु पूर्वं सः गृहस्थाश्रमे आसीत्, अतः बाल्यादारभ्य चिन्तयतु 50 वर्षपर्यन्तं तेन स्वकीयधर्म परिपालितः, अनन्तरं सः सन्यासी जातः, अनन्तरं यथार्थ सन्यासी वर्तते न। तथापि इदानीं यद्यपि तस्य मनसि न कापि कामना वर्तते, तथापि पूर्वाश्रमे तेन यः धर्मः आचरितः आसीत्, सः धर्मः इदानीं नास्ति, किन्तु तस्य संस्कारस्तु इदानीमपि वर्तते एव, तस्य संस्कारस्तु इदानीमपि वर्तते एव। अनन्तरं कदाचित् तेन संस्कारेण सः संस्कारः यदि कदापि पुनः प्रबलः भवति, तर्हि सः संस्कारः मध्ये विघ्नम् उत्पादयति, समाधौ वा सन्यासे विघ्नम् उत्पादयति। अतः एतादृशस्य संस्कारस्य कृतेपि अवसरः न भवेत्, संस्कारः वर्तते। न्यायः किं वदति? लशुनभाण्डन्याय। इदानीं चिन्तयतु, कश्चित् वैष्णवः वर्तते, अस्माकं स्वस्तिका वर्तते, तद्वत् न, अस्माभिः तु किं लशुनभक्षणमपि न क्रियते, लशुनभक्षणमपि जनाः न कुर्वन्ति किल, एकादश्यां वा एवं न कुर्वन्ति, लशुनभक्षणं न कुर्वन्ति। इदानीं चिन्तयतु, कश्चित् किञ्चित् मृत्पात्रं वर्तते, मृत्भाण्डः, मृत्पात्रं वर्तते, तस्मिन् पात्रे पूर्वस्मिन् दिवसे केनचित् शाकनिर्माणं कृतं, तत्र प्रभूतं लशुनं संस्थाप्य एवं सुस्वादु तेन शाकनिर्माणं कृतं, तद् सः भाण्डः चिन्तयतु भवत्याः वर्तते, तेन कृतम्, अनन्तरम् उक्तम्, अस्तु मया मम कार्यं समाप्तम् अस्ति, इदानीं तव कृते सम्यक् रूपेण सः मृत्तिकया एवं प्रक्षाल्य विम्बारद्वारा सर्वं प्रक्षाल्य तव कृते दत्तवान् सः। इदानीं यद्यपि तस्मिन् मृतभाण्डे लशुनं नास्ति, किन्तु कञ्चित् कालं यावत् लशुनस्य गन्धः तत्र तिष्ठति। यद्यपि लशुनसंयोगः इदानीं नास्ति, किन्तु कञ्चित् कालं यावत् तु सा लशुनबुद्धिः तत्र भवत्येव, दिनद्वयं वा दिनत्रयं भवत्येव, मृत्पात्रे भवत्येव अवश्यं। न तत् प्लास्टिक् वा एवं स्टील् मध्येपि भवति, अस्माकं घ्राणेन्द्रियं तथा सुदृढं नास्ति, तेन ग्रहणं कर्तुं शक्नुयात्, अन्यथा भवत्येव। यथा अहं इदानीम् इतः चलित्वा तत्र गतवान्, मम पादस्य गन्धः तत्र अस्ति, किन्तु अस्माकं घ्राणेन्द्रियं ग्रहीतुं न शक्नोति। शुनकः आगत्य साक्षात् वदति, तत्र गतवान् सः। अतः अवगतं किल लशुनभाण्डन्यायः। तद्वदेव आनन्दमये यद्यपि अवयवाः न सन्ति, किन्तु अतीत अनन्तरोपाधि इत्युक्ते विज्ञानमयादि ये कोशाः आसन्, तत्र अवयवाः आसन्, सा बुद्धिः अत्रापि अनुवर्तते। अतः अत्र प्रियादि अवयवयोगः इति यदुक्तमस्ति, सः वस्तुतः दोषः नास्ति इति समाधानमस्ति। तृतीयं किमासीत्? शारीरत्व श्रवणात्, तदत्र उच्यते। शारीरत्वमपि आनन्दमयस्य अन्नमयादि शरीर परम्परया प्रदर्श्यमानत्वात्। शारीरत्वस्य यद् श्रवणं श्रूयते आनन्दमयस्य, तदपि वस्तुतः अन्नमयादि प्रवाहकारणात् तत्र श्रूयते। यद्यपि आनन्दमयस्य शरीरं नास्ति, शारीरत्वम् अत्र नास्ति, किन्तु अन्नमय प्राणमय मनोमय विज्ञानमय पर्यन्तं शारीरत्वम् अस्ति, तद् अत्रापि श्रूयते केवलं, न पुनः साक्षादेव शारीरत्वं। आनन्दमयस्य शारीरत्वं साक्षात् नास्ति। कथं? संसारीवत्, जीववत्। यथा जीवस्य शारीरत्वं वर्तते, शारीरत्वं नाम सुख दुःख भोगायतनत्वं, तथा शारीरत्वम् एतस्य आनन्दमयस्य साक्षात् नास्ति। तस्मात् किं सिद्धम्? आनन्दमयः परः एव आत्मा इत्येव वस्तुतः एतस्मिन् अधिकरणे साध्यते। सिद्धान्तः अत्र पूर्णः। तस्मात् परः आत्मा नाम परमात्मा एव आनन्दमयः भवितुम् अर्हति, न तु
जीवात्मा इति मुख्यः सिद्धान्तः वर्तते। इदानीम् इतः परम् एतस्मिन् अधिकरणे यावन्ति सूत्राणि सन्ति तावन्ति सर्वाण्यपि सूत्राणि पुनः पुनः मुख्यः एव आत्मा न परमात्मा एव आनन्दमयः भवितुमर्हति इति भिन्नभिन्नरीत्या प्रतिपादयन्ति। पूर्वपक्षी पुनः प्रकारान्तरेण शङ्काम् उद्भावयति, तस्याः शङ्कायाः निराकरणं कृत्वा तां शङ्कां निराकृत्य आनन्दमयः परमात्मा इति सिद्धान्त्यते। तद्वयं पश्यामः। अतः द्वितीयं सूत्रमस्ति विकारशब्दान्नेति चेत् चेन्न प्राचुर्यात्, है ना। विकार शब्दात् न इति चेत न प्राचुर्यात् एवं पदच्छेदः। सूत्र से कहा अर्थ पूर्व पक्षी एवं वदति कि आनंदमयः इत्यत्र यः मयट प्रत्ययः वर्तते, है ना, अथवा प्रत्यय से अनन्तरं विचार आनंदमयः इति यः शब्दः वर्तते सः शब्दः विकारार्थः वर्तते। सः शब्दः विकारार्थः वर्तते। अब विकारार्थः वर्तते एतेन किम् आगतं? तर्हि विकारवान् जीवः भवति न तु परमात्मा। परमात्मा तु अविकारी अस्ति इति शास्त्रं वदति। आनन्दमयः शब्दः विकारवान् वर्तते, न विकारं बोधयति। तर्हि आनन्दमयः परमात्मा कथं भवितुमर्हति इति कारणेन आनन्दमयः जीवः भवेत् इति पूर्वपक्षी यदि वदति इति चेत् न, तदा भाष्यकार सूत्रकारः वदन्ति एवं न वक्तव्यं प्राचुर्यात्, है ना। आनन्दमय शब्दस्य नाम मयट शब्दस्य प्राचुर्यार्थेपि प्रयोगः भवति, है ना। केवलं विकारार्थे नास्ति, प्राचुर्यार्थेपि तस्य प्रयोगः वर्तते। इदानीम् एतस्मिन् विषये अत्र एतस्मिन् सूत्रे एवं विचार्यते कि अत्र मयट शब्दः कस्मिन् अर्थे प्रयुक्तः वर्तते, किं विकारार्थे प्रयुक्तः वर्तते अथवा प्राचुर्यार्थे प्रयुक्तः वर्तते, तद् विचार्यते। तदुच्यते अत्राह न आनन्दमयः परः आत्मा भवितुम् अर्हति इति पूर्वपक्षी वदति। कस्मात्? विकार शब्दात्। अत्र विकार शब्दः वर्तते, आनन्दमयः इत्यत्र विकार शब्दः वर्तते। कथं? तदुच्यते प्रकृतिवचनाद् अयम् अन्यः शब्दः। प्रकृतिवचनाद् इत्युक्ते आनन्दमयः इत्यत्र आनन्दमय इति समस्तं पदं वर्तते। तत्र पदद्वयम् अस्ति, एकं प्रकृतिपदम् अस्ति, एकं प्रत्ययपदम् अस्ति। प्रकृतिपदं किम् अस्ति? आनन्द इति प्रकृतिः वर्तते। मयट् इति मय आनन्दमयः इत्यत्र मयट् प्रत्ययः वर्तते। तर्हि मयट् इति कश्चित् प्रकृतिशब्दात् भिन्नः शब्दः वर्तते। अतः प्रकृतिवचनाद् अयम् इत्युक्ते अयं मयट् शब्दः विकारवचनः समधिगतः। तत् व्याकरणशास्त्रे अयं मयट् शब्दः विकारवचनः इति समधिगतः इति ज्ञायते। आनन्दमयः इति मयटः, आनन्दमयः इत्यत्र यत् मयट् वर्तते तस्य मयटः विकारार्थत्वात् मयट् शब्दः विकारार्थे अत्र प्रयुक्तः इति पूर्वपक्षी वदति। तस्मात् कथं? तदा पूर्वपक्षी वदति अन्नमय, प्राणमय, मनोमय, विज्ञानमय, आनन्दमय, सर्वत्र मयट् प्रत्ययः वर्तते। तर्हि अन्नमयाद् आरभ्य विज्ञानमय पर्यन्तं मयट् प्रत्ययः विकारार्थे वर्तते। तर्हि आनन्दमय इत्यत्रापि विद्यमान मयट् प्रत्ययः विकारार्थे एव, इत्युक्ते सर्वत्र विकारार्थे मयट् प्रत्ययः वर्तते। तस्मात् किम् आगतं? तदा उच्यते तेन तस्मात् अन्नमयादि शब्दवत् विकार विषयः एव आनन्दमय शब्दः। आनन्दमय शब्दः विकार विषयः एव वर्तते, इत्युक्ते जीवात्म विषय एव आनन्दमय शब्दः वर्तते इति चेत् न। इदानीं सूत्रकारः वदन्ति न प्राचुर्यार्थेपि मयटः स्मरणात्। व्याकरणे मयट् प्रत्ययः प्राचुर्यार्थेपि श्रूयते। केवलं विकारवाचके विकारवचने एव मयटः श्रवणं नास्ति, प्राचुर्यार्थेपि अस्ति। कथं? तदा व्याकरणसूत्रमस्ति तत् प्रकृतवचने मयट् इति सूत्रमस्ति। इति हि प्रचुरतायामपि मयट् स्मर्यते। कथं? तदा उदाहरणं दीयते यथा अन्नमयो यज्ञः। पश्यतु, इदानीम् अन्नमयः इत्यत्र मयट् प्रत्ययः वर्तते। इदानीम् अत्र अन्नमयः यज्ञः इत्यत्र मयट् यः शब्दः वर्तते सः विकारवाचकः नास्ति, अपि तु प्राचुर्यार्थकः वर्तते।
इत्युक्ते एतस्य कः अर्थः इति अन्नप्रचुर अन्नमयो हि यज्ञः इत्युक्ते अन्नप्रचुरः यज्ञः एवं किल यद्यपि अत्र अन्नमयः यः शब्दः वर्तते सः विकारवाचकः वर्तते विकारवाचकः इत्युक्ते अन्नस्य विकारः इदं यद् शरीरमस्ति तद् अन्नेन एव उपचितम् अन्नेन एव संवर्धितम् अन्नेन उत्पन्नम् अन्नेन संवर्धितम् अन्नेन उपचितं वर्तते अतः अत्र अन्नमय शब्दः विकारवाचकः वर्तते एवं न वक्तुं शक्यते अन्नस्य प्राचुर्यमस्ति अस्माकं शरीरे किन्तु अन्नस्य प्राचुर्यं वक्तुं शक्यते किन्तु तदपेक्षया अन्नस्य विकारः अयमर्थः अधिकः सङ्गच्छते अन्नस्य प्राचुर्यं प्राचुर्यं यदि एवं किञ्चित् विज्ञानदृष्ट्या पश्यामः तर्हि अन्नस्य तथा प्राचुर्यं नास्ति शरीरस्य ये अवयवाः सन्ति तत्र तु तर्हि तु जलमयं शरीरं वक्तव्यं भवेत् एवं वक्तुं शक्यते कि अस्माभिः यत्किमपि भुज्यते तत्र अन्नस्य प्राचुर्यं वर्तते सामान्यतया यत्किमपि अस्माभिः भुज्यते अन्नस्य प्राचुर्यम् अस्ति व्रीहि यव इत्यादि अतः तेन अन्नेन इदं शरीरं संवर्धितं वर्तते संवर्धितम् अस्ति तद्दृष्ट्या वक्तुं शक्यते किन्तु संवर्धितं नाम पुनः एतस्मिन् शरीरे नाम इदं शरीरम् अन्नस्य एव विकारः वर्तते विकार इति शब्दस्य अर्थः सर्वत्र दोष इति नास्ति अतः अन्नस्य विकार इत्युक्ते अन्नेन उत्पन्नम् अन्नेन संवर्धितम् अन्नेन एव उपचितम् इदं शरीरम् अस्ति इति अर्थः अस्ति अतः अत्र अन्नमयः इत्यत्र विकारः मयट् इति विकारार्थः इति अधिकं सङ्गच्छते किन्तु अन्नमयो हि यज्ञः इत्यत्र तु अन्नस्य सः यज्ञः अन्नस्य विकारः नास्ति अपि तु तस्मिन् यज्ञे घृताद्यपेक्षया अन्नस्य प्राचुर्यमस्ति अतः अन्नमयो हि यज्ञः इति उच्यते एवम् आनन्दप्रचुरं ब्रह्म आनन्दमय उच्यते ब्रह्म तु आनन्दप्रचुरं वर्तते तत्र तु निरतिशयः आनन्दः वर्तते आनन्दस्य प्राचुर्यं वर्तते निरतिशयानन्दः तत्र वर्तते अतः आनन्दप्रचुरः ब्रह्म आनन्दमय इति उच्यते तर्हि इदानीं पुनः प्रश्नः ब्रह्म आनन्दप्रचुरः वर्तते अन्नमयो हि यज्ञः इत्यत्र तु प्रत्यक्षेण दृश्यते यद् यज्ञे अन्नस्य प्राचुर्यमस्ति प्रत्यक्षेण दृश्यते किन्तु ब्रह्म आनन्दप्रचुरः वर्तते इति कथं ज्ञायते तदुच्यते तत् श्रुत्या एव ज्ञायते तैत्तिरीयश्रुति ब्रह्मानन्दवल्ली कथं वदति आनन्दप्रचुरत्वं च ब्रह्मणः कथं दर्शयति मनुष्यत्वाद् आरभ्य उत्तरोत्तरस्मिन् स्थाने शतगुणः आनन्दः मनुष्यस्य शतगुणः आनन्दः देवगन्धर्वस्य एवं रूपेण शतगुणः आनन्दः उक्त्वा ब्रह्मणः निरतिशयः आनन्दः इति श्रुतिः वदति इत्युक्त्वा ब्रह्मानन्दस्य निरतिशयत्व अवधारणात् ब्रह्मानन्दः निरतिशयः इति श्रुत्या एव अवधार्यते निश्चीयते तस्मात् अत्र प्राचुर्यार्थे मयट् वर्तते न तु विकारार्थे मयट् तेन आनन्दप्रचुरं ब्रह्म इति आयाति आनन्दमय शब्दस्य अर्थः आनन्दप्रचुरः ब्रह्म इति अर्थः आयाति तेन आनन्दमयः परमात्मा न तु जीवः इति इतोपि सूत्राणि सन्ति तद्वयं श्वः पश्यामः श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः